येनो बालिकागतमत्सराहं विश्वे देवासोऽधिगोदयामि स्महे प्रजयामा तनो धर्मारथावत्तिषदे सोमराजन् सरः प्रजायै हर्ये स्वरुडयेन्द्रमानरेरिष मापराथाः तेन स्ववत्नापदे भवन्तीन्द्राण्य शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं ध्यायेत् सर्वविघ्नोपशान्तये तदेवलग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव स्मरामि यत्र योगीश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् येषां मङ्गलाय तनो हरि लाभस्तेषां जयस्तेषां गुणस्तेषां पराभवः येषामिन्दीवरस्यां नमः अरुन्धती वसिष्ठाभ्यां नमः श्री सीतारामाभ्यां नमः सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमो नमः अपवित्रः पवित्रो वा सर्वावस्थृत्वा उद्दीप्य स्वजातवेदो पक्षन्निरुणधर्मम पशुगुश्च मह्य मावह जीवनं च दिशो दिशा साज्ञमेकार्थसंयुक्तं वह्निना योजितं भ्रियो गृहाणमङ्गलं दीपं त्रैलोक्य तिमिरावः भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहि मां नरकात् घोर दिव्यज्गोतर्नमोऽस्तु ते उद्दीप्य स्वजातवेदो भग्निरुरतिं मम पशुगुश्च मह्यवावः जीवने सूर्यादीनान्नवानां ग्रहाणामत्यन्ता सिद्धिरस्तु दीपस्वरूपश्रियै नमो नमः दीपस्वरूपश्रियै नमो नमः गन्धपुष्पाक्षरादि निक्षिप्य नमस्कारान् ఇందులో వడ్డీ అనుకున్నా ఏంటి ఉన్నాయా बलिमिच्छन्दो प्रेष्याः तेभ्यो बलिं पुष्टे कामो हरामि मयि पुष्टिं पुष्टे पदर्दधातु तेभ्यो घोरघोरतरेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः ॐ ह्रीं स्फुर स्फुर प्रस्फुर प्रस्फुर घोर घोर तनुरूप चट चट प्रचट प्रचट कह कह वम वम बन्धय बन्धय घातय घातय अघोर अस्त्राय उम्फटु भूत तृप्त्यर्थं समस्त भूत प्रेतादि समस्त ग्रहदोष परिहारार्थं पुष्पाण्डबलिं ददामि
స్వామి వెనకరా.